श्रीगुरुभ्यो नमः। एतेन शिष्टापरिग्रहाः अपि व्याख्याताः। अग्रिमम् अधिकरणम्। इदं पूर्वदेव अतिदेशाधिकरणमिति। यतः उक्तन्यायम् अन्यत्र अतिदिशति। यथा समन्वयाध्यायस्य अन्ते एतेन सर्वे व्याख्याताः व्याख्याताः इति अन्तिमम् अधिकरणमासीत्। एतेन साङ्ख्यस्मृतिनिराकरणेन अन्येपि एवं समन्वय अन्यत्र समन्वयं ब्रुवन्त्यः स्मृतयः व्याख्याताः भवन्ति इति। तद्वदेव अत्रापि एतेन इत्युक्ते साङ्ख्यतर्कनिराकरणेन। तत्र तु समन्वयविषये आसीत्, इदानीम् इदं तु तर्कविषये। वेदान्तवाक्यानां ब्रह्मणि न समन्वयः किन्तु अन्यत्रैव समन्वयः इति वदताम् आशयः खण्डितः इति खलु तत्र अर्थः। तद्वदेव अत्रापि वेदान्तवाक्यैः निर्दिष्टं यत् तत्त्वं तत् साङ्ख्यस्मृत्युक्तेन तर्केण विरुद्धम् इत्याशङ्काय परिहाराय एकम् अधिकरणं कृतम्। अनेनैव न्यायेन अन्यदर्शनीयानां ये आक्षेपाः ये तर्काः तेषामपि खण्डनं कृतप्रायम् इति निर्णयाय एकम् अधिकरणम्। एतेन शिष्टापरिग्रहाः अपि व्याख्याताः। वैदिकस्य दर्शनस्य प्रत्यासन्नत्वात् गुरुतरतर्कबलोपेतत्वात् वेदानुसारिभिश्च कैश्चित् शिष्टैः केनचिदंशेन परिगृहीतत्वात् प्रधानकारणवादं तावद् व्यपाश्रित्य यस्तर्कनिमित्तः आक्षेपो वेदान्तवाक्येषु उद्भावितः स परिहृतः इति। प्रधानमल्लनिबर्हणन्यायम् अत्रापि सूचयति। साङ्ख्यदर्शनं वैदिकस्य दर्शनस्य अत्यन्तं सन्निकृष्टं, वैदिकस्य दर्शनस्य प्रत्यासन्नत्वात् अत्यन्तं निकटवर्तित्वात् गुरुतरतर्कबलोपेतत्वात् अनेके तर्काः तत्र बलं यच्छन्ति इति तादृशतर्कविशिष्टत्वात् वेदानुसारिभिश्च कैश्चित् शिष्टैः केनचिदंशेन परिगृहीतत्वात्। शिष्टानां परिग्रहो वर्तते खलु, तर्हि आदर्तव्यम् इत्युक्ते एकः अंशः शिष्टैः परिगृहीतमिति कृत्वा सर्वम् आद्रियते इति नास्ति। श्रुतिविरुद्धः अंशस्तु त्यक्तव्य एव। अथवा शिष्टैः परिगृह्यते इत्यस्यापि केनचिदंशेन परिगृह्यते इत्येव अर्थः, सर्वांशेन परिगृह्यते इति नास्ति इति। केनचिदंशेन परिगृहीतत्वात् प्रधानकारणवादं तावद् व्यपाश्रित्य यस्तर्कनिमित्तः आक्षेपः वेदान्तवाक्येषु उद्भावितः सः परिहृतः। इदानीम् अन्वादिवादव्यपाश्रयेणापि कैश्चित् मन्दमतिभिः वेदान्तवाक्येषु पुनस्तर्कनिमित्तः आक्षेपः आशङ्क्यते इत्यतः प्रधानमल्लनिबर्हणन्यायेन अतिदिशति। अन्वादिकारणवादमाश्रित्यापि केचन वेदान्तवाक्यैः निर्णीतं ब्रह्मजगत्कारणतावादं खण्डयितुं तर्काः क्रियेरन्। तेऽपि तर्काः परिहर्तव्या एव इति अस्माकं कार्यं दीयते, उक्तन्यायेन परिहर्तव्यम् इति। अत्र रत्नप्रभाकारैः वर्णितं साङ्ख्यस्मृतौ निराकृतायां पुनः काणादादीनां तर्कस्य किमर्थम् अवकाशः इति चेत् तत्र एका अधिकाशङ्का भवति इति। ते शिष्टैः न परिगृहीता खलु केनचिदप्यंशेन, तत्र कथम् आशङ्का इति चेत् तथा न। कैश्चिन् मन्दमतिभिः तदपि आद्रियेत इत्युक्ते कथम् आद्रियेत इति चेत् यद्यपि साङ्ख्यादयस्तु साङ्ख्यादयः इति मास्तु, साङ्ख्याः प्रधानमल्लत्वेन इदानीं भवता गृहीताः, परन्तु यदा तर्कनिमित्तः आक्षेपः कर्तव्यो भवति तदा कस्य अधिकं सामर्थ्यं भवति इति चेत् प्रसिद्धतार्किकाः ये ते अन्ये एव खलु। एतेपि तर्कं निमित्तं स्वसिद्धान्तम् उपस्थापयन्ति इति कृत्वा तार्किकाः इति भवता उक्ताः, परन्तु तदपेक्षया तार्किकत्वेन प्रसिद्धिः केषां वर्तते? काणादादीनामेव वर्तते।
काणादगौतमीयादीनामेव प्रसिद्धतार्किकत्वं लोके व्यवह्रियते। यतोहि ते तर्कमेव विशिष्य निरूपयन्ति। साङ्ख्यास्तु किञ्चिदेव तर्कम् उक्त्वा स्वसिद्धान्तं प्रतिष्ठाप्य अन्यत्र गच्छन्ति। तत्र विशिष्य तर्केण योजनं तु तथा कर्तुं समर्थाः न दृश्यन्ते, यथा गौतमीयाः काणादाश्च तर्कान् कुर्वन्ति इति दृश्यते। यतोहि अचेतनप्रधानकारणवादः तर्कनिमित्तः इति उच्यते, तावदेव। तदुपरि अनेकेषु अंशेषु विशिष्य तर्काः तैः प्रदर्श्यन्ते वा इत्युक्ते प्रतिज्ञामात्रेण प्रदर्श्यन्ते, तस्य उपपादनाय यत्नविशेषस्तु साङ्ख्यैः न कृतः दृश्यते। पश्यन्तु, प्रकृतेर्महान् महत्तत्त्वम् उत्पन्नं, महत्तत्त्वात् अहङ्कारः उत्पन्नः, अहङ्कारात् पञ्चतन्मात्राणि इति कश्चित् क्रमः तैः उच्यते। अत्र कश्चित् पृच्छति इति मन्यतां, प्रकृतेर्महत्तत्त्वम् इत्येव किमर्थं वक्तव्यं? प्रकृतेः अहङ्कारः, अहङ्कारात् महत्त्वत्वम् इत्युच्यताम्, महत्तत्वात् पञ्चतन्मात्राणि इति उच्यताम् इत्यादि विषये ते बहु न परीक्षां कृतवन्तः इति भाति। तदीयग्रन्थेषु तत्र किञ्चित् नियामकं तर्कनिमित्तं नियामकम् उक्तं वा इति सन्देहः एव। किञ्चित् स्मृतिप्रसिद्धिबलात् तथा वदामः इति वदस्ति। एतादृशे अवान्तरेषु विषयेषु एतादृशेषु तर्कनिमित्तः पराक्रमः तैः न तथा क्रियमाणो दृश्यते, यथा काणादाः गौतमीयाश्च स्वप्रमेयसाधनाय तर्कान् अवतारयन्ति तथा। काणादाः गौतमीयाश्च तथा न, ते परमाणोः द्वणुकमेव उत्पद्यते, द्वणुकात् त्रिणुकमेव उत्पद्यते, तत्र क्रमं सम्यक् वर्णयन्ति, तत्र विशिष्य यत्नेन तर्कं निरूपयन्ति च। सर्वत्र तर्कं समर्थयन्ति। सप्तपदार्थकल्पना कुतः एतादृशी इत्यत्र सर्वत्र तर्को वर्तते पदार्थकल्पनायाम् इति कृत्वा ते एव लोके दार्शनिकेषु विशिष्टास्तार्किकाः गण्यन्ते। तस्मात् तर्कनिमित्ते आक्षेपे कर्तव्ये केवलं साङ्ख्यानां तर्कपरिहृतः इत्येतावता सर्वं साधितम् इति न मन्तव्यं। तदपेक्षया तर्के विशारदाः वर्तन्ते एते इति कृत्वा तेषाम् अपि तर्काणां स्वयमेव परिहारस्तु न भवति इति आशङ्कमानं प्रति इदमाह। तथा न इति, तेषामपि तर्काणां परिहारः भवत्येव। कथं भवति इति नोच्यते, स्वयमेव अस्माभिः परिहर्तुं शक्यते इति, तत्र अतिदेशं करोति इति। एतेन शिष्टापरिग्रहाः अपि व्याख्याताः। एवञ्च किञ्चित् अधिका शङ्का वक्तव्या, सा इत्थं वक्तव्या इत्येव। तत्र तेषां भवति किल, महत्परिमाणं ब्रह्म कथम् अल्पपरिमाणस्य प्रपञ्चस्य उपादानं भवति इति ते पृच्छेयुः। अल्पपरिमाणमेव वस्तु महापरिमाणं प्रति कार्यं प्रति उपादानम् इति लोके दृश्यते। यदा तदीयप्रक्रियामादाय सः पृच्छति, अल्पपरिमाणं कपालद्वयं, तदपेक्षया अधिकपरिमाणस्य घटस्य कारणं दृष्टम्। अल्पपरिमाणस्तन्तुः अधिकपरिमाणस्य एवं वा? सर्वेषां तथा अनुभवः अस्ति वा? मया सम्यगेव श्रूयते। तर्हि तत्रत्य क्लेशः एव स्यात्। अस्तु, पश्यामः। किमुक्तम्? एवं अल्पपरिमाणं कार्यं प्रति महापरिमाणं कारणम् इति तु लोके न दृश्यते। महत्परिमाणं परममहत्परिमाणं ब्रह्म इति वक्तव्यं। तस्य अल्पपरिमाणं प्रपञ्चं प्रति उपादानत्वं न सङ्गच्छते इत्यादि अनेके तर्काः कर्तुं शक्याः तैरपि। तेपि परिहर्तव्याः, स्वयमेव अस्माभिः परिहर्तव्याः। किञ्चित् विचार्यते चेत् लौकिकैः दृष्टान्तैः तेषामपि न्यायानां तासामपि व्याप्तीनां विभिचारः प्रदर्शयितुं शक्यते इति। यथा अत्रैव पश्यन्तु, इदानीम् उक्तं कारणं तु अधिकपरिमाणं, कार्यं न्यूनपरिमाणम् इति न भवति इति उच्यते वा? तथा न लोके तद्विपरीताः अपि विपरीतान्यपि स्थलानि भवन्ति, कार्यकारणभावस्थलानि। तत्र तूलराशिः अस्ति,
तूलं स्वीकृत्य वर्तिका क्रियते। तत् तूलराशेः यदा तूलतादशायां पश्यन्तु तस्य परिमाणम् अधिकं, यदा तस्य सङ्ग्रहणं कृत्वा वर्तिका क्रियते तदा तस्य परिमाणं स्वल्पम् एवमपि दृश्यते। तूलावस्थायां तूलपिण्डम् अधिकपरिमाणं दृश्यते, तत्र वर्तिका यदा क्रियते तदा परिमाणं न्यूनं जातम्, इदमपि द्रष्टव्यम्। एवञ्च एतादृशतर्काणामपि बहुत्र सञ्चारः अस्ति, कुत्रचित् नास्ति इत्येव। तस्मात् अपरिहार्याः न भवन्ति। महापटात् खण्डपटोत्पत्तिः। महापटात् खण्डपटोत्पत्तिः तदपि अस्ति। एवम् अग्रे पश्यामः। इदानीं सूत्रार्थः वर्णनीयः। परिगृह्यन्ते इति परिग्रहाः, न परिग्रहाः, अपरिग्रहाः, शिष्टानाम् अपरिग्रहाः, शिष्टापरिग्रहाः इति विग्रहः कर्तव्यः। परिगृह्यन्ते इति परिग्रहाः कर्मव्युत्पत्त्या परिग्रहविषयाः इत्यर्थः। परिगृह्यन्ते शिष्टैः परिगृह्यन्ते इति उच्यते खलु। तर्हि परिगृह्यन्ते इति परिग्रहाः के? साङ्ख्यादिस्मृतयः। परिगृह्यन्ते इति परिग्रहाः काः इति साङ्ख्यादिस्मृतयः परिगृह्यन्ते शिष्टैः। तस्मात् परिग्रहशब्देन साङ्ख्यादिस्मृतयो ग्राह्याः। न परिग्रहाः अपरिग्रहाः इत्युक्ते काणादादिस्मृतयो ग्राह्याः। ताः स्मृतयः शिष्टैरपि न केनाप्यंशेन परिगृहीताः दृश्यन्ते। इत्युक्ते पुराणादिषु वा इतिहासादिषु वा अन्यत्र मन्वादिस्मृतौ वा साङ्ख्यस्मृत्युक्तानां तत्त्वानां कियन्मात्रेण वा परिग्रहणं दृश्यते। यद्यपि ते तैरुक्त अर्थे न स्युः ते शब्दाः, परन्तु ते शब्दाः वा प्रत्यभिज्ञायन्ते इति वक्तुं शक्यते। परन्तु गौतमोक्तप्रक्रिया वा कणादोक्तप्रक्रिया वा कुत्रापि न दृश्यते। अतः ते अपरिग्रहाः, न परिग्रहाः अपरिग्रहाः, शिष्टानाम् अपरिग्रहाः, शिष्टापरिग्रहाः, एवं विग्रहो वक्तव्यः। किमर्थं विशिष्य विग्रहः प्रदर्शितः इत्युक्ते शिष्टैः अपरिग्रहाः, शिष्टापरिग्रहाः इति एवं साक्षात् विग्रहः तृतीयासमासः न सम्भवति, अत्र सूत्रं नास्ति इति उच्यते। साक्षात् अत्र तृतीया तत्पुरुषसमासं वक्तुं सूत्रं नास्ति, अतः एवं विग्रहः वक्तव्यः। एतेन शिष्टापरिग्रहाः अपि व्याख्याताः इति सूत्रम्। एतेन प्रकृतेन प्रधानकारणवादनिराकरणेन शिष्टैः मनुव्यासप्रभृतिभिः केनचिदप्यंशेन अपरिगृहीताः ये अन्वादिकारणवादाः ते अपि प्रतिषिद्धतया व्याख्याताः निराकृताः इत्यर्थः द्रष्टव्याः। तुल्यत्वान् निराकरणं कारणस्य इति निराकरणे कारणं तुल्यं न अत्र पुनराशङ्कितव्यं किञ्चिदस्ति। तुल्यमत्रापि परमगम्भीरस्य जगत्कारणस्य तर्कानवभासत्वम् इत्युक्ते अत्र न्यायः कः चिदेष्टव्यः इत्युक्ते इदमेव अन्ततो गत्वा तर्काप्रतिष्ठानादिति न्यायः। परमगम्भीरं यद् जगत्कारणं तद्विषये केवलेन तर्केण प्रत्यवस्थातुं न शक्यते। ये केचन विपरीततर्काः भवन्ति ते लोके एव तत्र व्यभिचरिताः दृश्यन्ते इत्युक्त्वा निराकर्तव्यं। केवलेन तर्केण अत्र न प्रत्यवस्थातव्यम् इत्ययम् अंशस्तु अतितेष्टव्यः, तेषां प्रत्यपि वक्तव्यं। तुल्यम् अत्रापि परमगम्भीरस्य जगत्कारणस्य तर्कानवगाह्यत्वं, तर्कस्य च अप्रतिष्ठितत्वम्, एतादृशे विषये तर्कस्य अप्रतिष्ठितत्वं न तु सर्वत्र। अन्यथानुमानेऽप्यविमोक्षः आगमविरोधः इत्येवं जातीयकं निराकरणकारणम्। सर्वं साङ्ख्यस्मृते निराकरणे यथा वर्तते तथा अन्यासां निराकरणे अपि तुल्यम् इति तदधिकरणं जातम्। भोक्त्रापत्तेरविभागश्चेत् स्याल्लोकवत् अन्यथा पुनः ब्रह्मकारणवादस्तर्कबलेनैव आक्षिप्यते।
इदानीं तर्कबलेन आक्षेपो न कर्तव्यः इत्युक्तं खलु इत्युक्ते उक्तं तावता तर्कस्य परिहारो न कर्तव्यः इति न तर्कास्तु क्रियन्ते चेत् तस्य परिहारः वक्तव्यः इदं तु वर्तते यद्यपि तर्कबलेन न प्रत्यवस्थातव्यम् इति अस्ति तथापि प्रत्यवतिष्ठन्ते पूर्वपक्षिणः यदि प्रत्यवतिष्ठन्ते तर्हि समाधानं वक्तव्यमेव खलु तस्मात् अधिकरणानि क्रियन्ते अग्रे अपि तर्कनिमित्तम् आक्षेपं पुरस्कृत्य अधिकरणानि क्रियन्ते एवञ्च पूर्वाधिकरणं तस्यैव शेषभूतं नविलक्षणत्वाधिकरणे अन्ते यत् सूत्रं प्रवृत्तं तर्काप्रतिष्ठानाद् अन्यथानुमेयमिति चेत् इति यदुक्तं तस्य अन्यत्रापि योजनं कर्तव्यम् इति योजनं न भवति वा इति अधिकाशङ्कां पुरस्कृत्य तद् भवत्येव इति वक्तुं प्रतिज्ञामात्रेण तदपि कर्तुं शक्यते एव तर्कास्तु व्यभिचारयितुं शक्यन्ते एव इत्येतत् प्रदर्शनाय एकमधिकरणं तावता तर्काः अन्यैः क्रियमाणास्तर्काः कथं प्रत्याख्यातव्याः इति तु न सिद्धं भवति तर्हि तत्र निरूपणाय अन्यान् तर्कान् आदाय पुनः प्रत्यवस्थानं क्रियते अन्यथा पुनः ब्रह्मकारणवादः तर्कबलेनैव आक्षिप्यते यद्यपि श्रुतिः प्रमाणं स्वविषये भवति तथापि प्रमाणान्तरेण विषयापहारे अन्यपरा भवितुमर्हति अत्र किमुक्तं अतिगम्भीरं भावयाथात्म्यम् आगमैकसमधिगम्यं वर्तते केवलेन तर्कबलेन न प्रत्यवस्थातव्यम् आगमोक्तः अर्थः अनुसर्तव्यः इत्युक्तं तदुपरि इदानीं चिन्त्यते यद्यपि श्रुतिः प्रमाणं स्वविषये भवति सत्यम् एतादृशविषयः श्रुत्या अवगन्तव्यः स्वविषये प्रमाणं भवति तथा तर्हि श्रुत्युक्तं स्वीक्रियताम् एवमेव इति न वक्तव्यं यतोहि तथापि प्रमाणान्तरेण विषयापहारे अन्यपरा भवितुमर्हति श्रुतिः किं परा इत्यपि यदा परीक्ष्यते तदानीं श्रुत्युक्तनिर्णयाय अपि तर्कविरोधः परिहर्तव्यः श्रुत्युक्तस्य अर्थस्य निर्णयो जातश्चेत् इदमेव श्रुत्या उच्यते इति श्रुत्युक्तार्थनिर्णयो जातश्चेत् भवता इदं वक्तव्यम् आगमेन उक्तमेव स्वीकर्तव्यं तर्केण किमपि न कल्पनीयम् इति सम्यगेव परन्तु आगमोक्तं किम् इति निर्धारणीयं तत्र यदा उपपत्तयः विरुद्धाः दृश्यन्ते तर्हि आगमार्थोपि न निर्णीतो भवति इत्यस्ति सत्यमेव खलु सत्यमेव तर्हि तर्काः पुनः श्रोतव्या नाम परिहर्तव्याः ये तर्काः आगमविरोधिनः उपस्थाप्यन्ते तान् अपरिहृत्य आगमोक्तं स्वीक्रियताम् इति कथनं व्यर्थं भवति आगमोक्तं किम् इत्येतस्य अनिर्णीतत्वात् एतावत्पर्यन्तं तस्मात् अग्रेपि तर्कनिमित्ताः आक्षेपाः परिहर्तव्याः एव भवन्ति यतोहि न परिह्रियन्ते तर्हि आगमेन किमुक्तमिति सन्दिग्धं भवति तर्हि सन्दिग्धस्य तस्य वाक्यस्य अन्यार्थनयनमपि सम्भाव्यते यथा मन्त्रार्थवादौ प्रमाणान्तरेण विषयापहारे श्रुतेरपि अन्यपरत्वं स्वीक्रियते किल तत्र मन्त्रार्थवादयोः तर्कोपि स्वविषयात् अन्यत्र अप्रतिष्ठितः स्यात् यथा धर्माधर्मयोः तर्कोपि स्वविषयात् अन्यत्र अप्रतिष्ठितः स्यात् यथा धर्माधर्मयोः अस्य अर्थः कः इत्युक्ते परिसङ्ख्याविधिः इत्युच्यते किल तद्वत् तर्कोपि स्वविषयात् अन्यत्र अप्रतिष्ठितः स्यात् अन्यत्रैव अप्रतिष्ठितः स्यात् इति न तु स्वविषये इत्युक्ते यत्किमपि प्रमाणम् अतः तर्कविषये विशिष्य वक्तव्यं नास्ति यत्किमपि प्रमाणं स्वस्य विषये प्रतिष्ठितं ततो अन्यत्र अप्रतिष्ठितं तावदेव तर्कोपि स्वविषयात् अन्यत्रैव अप्रतिष्ठितः न तु स्वविषये तर्केण अवगन्तव्याः अनेके विषयाः सन्ति तत्र तु तर्कस्य प्रतिष्ठा वक्तव्या एव यथा धर्माधर्मयोः इति धर्माधर्मौ तर्कस्य विषयौ न तस्मात् धर्माधर्मनिर्णयविषये साक्षात् तर्कस्य प्रवृत्तिर्नास्ति केवलेन तर्केण अयं धर्मः इति निर्णीयते इति नास्ति सम्यक्
यथा केवलस्य तर्कस्य सः विषयो न इति। किमतो यद्येवम् अतः इदमुक्तं यत् प्रमाणान्तरप्रसिद्धार्थबाधनं श्रुतेः इति। प्रमाणान्तरप्रसिद्धार्थबाधनं श्रुतेः इदमुक्तं यत् प्रमाणान्तरप्रसिद्धार्थबाधनं श्रुतेः श्रुतिः इदम् अयुक्तं अन्यथा पठितम्। अतः इदम् अयुक्तं किम् अयुक्तं श्रुतेः प्रमाणान्तरप्रसिद्धार्थबाधनम् अयुक्तं। श्रुत्या प्रमाणान्तरप्रसिद्धस्य अर्थस्य बाधनं न कर्तव्यं। श्रुतेः इति कर्तरि षष्ठी श्रुतिकर्तृकं प्रमाणान्तरप्रसिद्धार्थबाधनम् अयुक्तं। श्रुतिः तथा न कर्तुं प्रभवति इति प्रमाणान्तरेण निर्णीतः अर्थः श्रुत्या बाधितुं न शक्यते। कथं पुनः प्रमाणान्तरप्रसिद्धोऽर्थः श्रुत्या बाध्यते इति। अत्र सिद्धान्ती शङ्कते, भोः प्रमाणान्तरेण प्रसिद्धः कः अर्थः इदानीम् अस्माभिः श्रुत्या बाध्यते इत्युच्यते। कोऽपि अर्थो न बाध्यते खलु इत्युक्ते बाध्यते इति उच्यते पूर्वपक्षिणा। इदानीम् अधिकरणे पूर्वपक्षः आरभ्यते। अत्रोच्यते प्रसिद्धो ह्ययं भोक्तृभोग्यविभागो लोके भोक्ता चेतनः शारीरः भोग्याः शब्दादयो विषयाः इति। यथा भोक्ता देवदत्तो भोज्यः ओदनः इति तस्य च विभागस्य अभावः प्रसज्येत। यदि भोक्ता भोग्यभावमापद्येत भोग्यं वा भोक्तृभावमापद्येत तयोश्च इतरेतरभावापत्तिः परमकारणात् ब्रह्मणः अनन्यत्वात् प्रसज्येत। न चास्य प्रसिद्धस्य विभागस्य बाधनं युक्तम् इति। किमुक्तं यदि ब्रह्मणो जगत्कारणत्वम् उच्येत तर्हि लोके भोक्तृभोग्यभावः न स्यात्। अयम् एकः विपरीततर्कः उद्भाव्यते। कथम् इति चेत् ब्रह्मणः जगत्कारणत्वं कीदृशस्य ब्रह्मणः उच्यते? अद्वितीयस्य ब्रह्मणः जगत्कारणत्वम् उच्यते। तदपि कीदृशं कारणत्वम् उच्यते? उपादानकारणत्वम् अभिन्ननिमित्तोपादानकारणत्वं भवता उच्यते। तत्रापि विशिष्य उपादानकारणत्वम् उच्यते। तत्रैव क्लेशः। यदा अद्वितीयस्य ब्रह्मणः उपादानकारणत्वम् उच्यते तर्हि किं भवति? अद्वितीयस्य इत्यपि नापेक्षते। एवम् अद्वितीयस्य इति अपेक्षते, तदा एव तर्कः सङ्गच्छति। अद्वितीयस्य ब्रह्मणः यदा प्रपञ्चं प्रति उपादानत्वम् उच्यते तदा प्रपञ्चे भोक्तृभोग्यविभागः अप्रसिद्धः स्यात्। भोक्तृभोग्यविभागः भज्येत इति। कथमेवम् इति चेत् प्रपञ्चे ये चेतनाः ये च अचेतनाः तत्र चेतनाः भोक्तारो भवन्ति अचेतनाश्च भोग्याः भवन्ति इति प्रसिद्धमस्ति। इदमुभयमपि ब्रह्माभिन्नमेव भवन्मतानुसारेण। यतः ब्रह्मणः अद्वितीयत्वस्वीकारात् ये भोक्तारो भवन्ति ते तत्त्वमसि इति श्रुत्या ब्रह्माभिन्नाः। ये च भोग्याः भवन्ति पदार्थाः ते अपि उपादान उपादेय भाव स्वीकारेण ब्रह्माभिन्नाः। यतः अभिन्नत्वे सत्येव उपादानोपादेय भावः सङ्गच्छते इति कृत्वा यदि उपादानोपादेय भावः स्वीक्रियते तर्हि तेपि ब्रह्मणा सह अभिन्ना एव भवन्ति इति कृत्वा तदभिन्नाभिन्नस्य तदभिन्नत्वम् इति न्यायः लोके प्रसिद्धः। तदभिन्नाभिन्नस्य तदभिन्नत्वं न्यायः। अनेन न्यायेन भोक्तृभोग्ययोः ऐक्यं स्यात्। प्रपञ्चोऽपि ब्रह्माभिन्नः नाम भोग्यप्रपञ्चोऽपि ब्रह्माभिन्नः भोक्तृप्रपञ्चोऽपि ब्रह्माभिन्नः। भोक्तृप्रपञ्चो नाम प्राणिजातम् इत्यर्थः। भोग्यप्रपञ्चोऽपि ब्रह्माभिन्नः भवन्मते भोक्तृप्रपञ्चोऽपि ब्रह्माभिन्नः। तर्हि उभयोरपि ब्रह्माभिन्नत्वे तदभिन्नाभिन्नस्य तदभिन्नत्वं भोग्यप्रपञ्चस्य भोक्तृप्रपञ्चस्य च अभिन्नत्वं स्यात् इति न्यायेन पूर्वपक्षं करोति। तथा च अद्वितीयस्य ब्रह्मणः यदि प्रपञ्चोपादानत्वम् उच्येत तर्हि
अयं भोक्तृभोग्यविभागः प्रविलीनो भवेत् इति। प्रसिद्धो ह्ययं भोक्तृभोग्यविभागो लोके भोक्ता चेतनः शारीरः जीवः भोग्याः शब्दादयो विषयाः यथा भोक्ता देवदत्तो भोज्यः ओदनः इति अयं विभागः लोके प्रसिद्धः। देवदत्तो भोक्ता ओदनः भोज्यः इति। तस्य च विभागस्य अभावः प्रसज्येत। यदि भोक्ता भोग्यभावमापद्येत भोग्यं वा भोक्तृभावमापद्येत तयोश्च इतरेतरभावापत्तिः इतरेतरभावो नाम ऐक्यं तयोश्च भोक्तृभोग्ययोः इतरेतरभावापत्तिः कुतः परमकारणात् ब्रह्मणः अनन्यत्वात् परमकारणं यद् ब्रह्म ततः अभिन्नत्वात् प्रसज्येत। न चास्य प्रसिद्धस्य विभागस्य बाधनं युक्तं प्रसिद्धः अयं विभागः तस्य बाधनं न कर्तव्यं। यथा तु अद्यत्वे भोक्तृभोग्यविभागो दृष्टः तथा अतीतानागतयोरपि कल्पयितव्यः। इदानीं दृष्टश्चेत् कालान्तरेपि एवमेव इति कल्पयितव्यं। तस्मात् प्रसिद्धस्यास्य इत्युक्ते इदं किमर्थम् उक्तम् इत्युक्ते अद्य तथा अस्तु सर्वकालेपि एवमेव इति भवता निर्णेतुं शक्यते वा इत्युक्ते दृष्टानुसारेण कल्प्यमाने तथैव निर्णेतव्यम् इति। तस्मात् प्रसिद्धस्यास्य भोक्तृभोग्यविभागस्य अभावप्रसङ्गात् अयुक्तमिदं ब्रह्मकारणता अवधारणम् इति चेत् इति कश्चित् चोदयेत्। एवं कश्चित् यदि पृच्छेदेव तर्हि तं प्रति ब्रूयात्। किं ब्रूयात्? स्याद् लोकवत् इति ब्रूयात्। भोक्त्रापत्तेरविभागश्चेत् एवं वा? ब्रह्माभिन्नत्वम् अस्त्येव तथापि भोक्तृभोग्यविभागः नास्तीति न तस्मिन् व्यावहारिकः भेदः भवति। कथम् इति? कथं भवति इति कथनेन भवति वा? तदभिन्नाभिन्नस्य तदभिन्नत्वमिति न्यायः तिष्ठति। एवम् अस्तु इष्टमेव तत् तदभिन्नाभिन्नस्य तदभिन्नत्वम् इष्टं। तर्हि तदभिन्नत्वमेव आगतं। भोक्तृभोग्ययोः ऐक्यम् आगतं खलु तदिष्टं वा? मम वास्तविकम् ऐक्यमेव भेदो नास्ति। भोक्तृभोग्ययोर्वा? भोक्तृभोग्ययोः वास्तविकम् ऐक्यम् इति कुत्र अस्ति? देवदत्तस्य ओदनस्य च ऐक्यम् इति अस्ति वा? ब्रह्माभिन्नत्वमस्ति खलु। ब्रह्माभिन्नत्वमस्तु देवदत्तस्य च ओदनस्य च ऐक्यम् इति अस्ति वा? ब्रह्मार्पणं ब्रह्महवि इत्यस्य अन्यः अर्थः। ब्रह्मार्पणं ब्रह्महवि इत्युक्ते तथा न मन्तव्यम्। लोकप्रसिद्धः भोक्तृभोग्यभावोऽपि न स्यात् इति पृष्टे अस्तु इति इष्टापत्या न परिहर्तव्यं। भोक्तृभावः यः विभागेन लोकप्रसिद्धः भोक्ता अन्यः भोग्यमन्यत् इत्ययं विभागः व्यवहारसिद्धो विभागः स एव आक्षिप्यते। सोऽपि न स्यात् इत्येव आक्षेपः। व्यवहारसिद्धः यः विभागः सोऽपि न स्यात् इत्येव आक्षेपः। तत्रैव समाधानं दातव्यं। तथा न लोकवत् इति। कथं लोकवत् इत्यस्य अभिप्रायं वर्णयति। उपपद्यते एवायम् अस्मत्पक्षेऽपि विभागः एवं लोके लोके दृष्टत्वात् इति। लोके एवं दृश्यते। कुत्र कथं दृश्यते इत्युक्ते तदभिन्नाभिन्नस्य तदभिन्नत्वम् इति सर्वत्र तथा न दृश्यते इति। तदभिन्नाभिन्नस्य तदभिन्नत्वम् इति न्यायः सर्वत्र न दृश्यते। अयमपि न्यायः क्वचित् व्यभिचरितः दृश्यते। पश्यन्तु। उपपद्यते एवायम् अस्मत्पक्षेऽपि विभागः एवं लोके दृष्टत्वात् इत्युक्ते तदभिन्नाभिन्नत्वमस्ति परन्तु तदभिन्नत्वं नास्ति इति। तथा हि समुद्रात् उदगात्मनः अनन्यत्वेपि तद्विकाराणां फेन वीची तरङ्गबुद्बुदादीनाम् इतरेतरविभागः इतरेतरसंश्लेषादि लक्षणश्च व्यवहारः उपलभ्यते इति। पश्यन्तु। समुद्रः वर्तते। समुद्रे वीची वर्तते। फेनाः वर्तन्ते। तत्र फेनोपि समुद्राभिन्नः वीची अपि समुद्राभिन्नः उदकत्वेन रूपेण एवञ्च केनचित् रूपेण अभिन्नत्वम् उभयोः वर्तते। परन्तु फेनः वीची च एको न। लोके फेनोपि समुद्रः वीची अपि समुद्रः इति व्यवहारस्तु इष्टः। परन्तु फेनो वीची इति व्यवहारो न दृष्टः नेष्टः। एवं लोके दृश्यते।
एवञ्च उभयोरपि समुद्रात्मना अभिन्नत्वेपि परस्परं भेदो वर्तते, परस्परं भेदेन व्यवहारश्च वर्तते, विलक्षणं स्वरूपं च दृश्यते, वीच्याः स्वरूपम् अन्यत्, फेनस्य स्वरूपम् अन्यत् इति दृश्यते। पश्यन्तु, समुद्रात् उदकात्मनः अनन्यत्वेपि लोके एवं दृश्यते, स्यात् लोकवत् इति सूत्रकारेण उक्तं। लोके एव अस्य नियमस्य व्यभिचारो दृश्यते। समुद्रात् उदकात्मनः अनन्यत्वेपि उदकात्मनः समुद्रात्, उदकात्मना इति तृतीया न, उदकात्मनः समुद्रात् इति किमर्थम् उक्तम्? उदकात्मना अनन्यत्वं वक्तुमेव। उदकात्मकः खलु समुद्रः, तत्सकाशात् अनन्यत्वं वर्तते तद्विकाराणां सर्वेषां, फेन वीची तरङ्ग बुद्बुदादीनां। फेनः समुद्रः, वीची तरङ्गः, वीची समुद्रः, तरङ्गः समुद्रः, बुद्बुदः समुद्रः, सर्वोपि समुद्र एव। परन्तु फेनस्तु न वीची, वीची न तरङ्गः, तरङ्गो न बुद्बुदः इत्येवं इतरेतरविभागः, न केवलं विभागः, इतरेतरसंश्लेषादिलक्षणश्च व्यवहारः, इतरेतरसम्बन्धादिव्यवहारोऽपि वर्तते। भेदमादाय कर्तव्याः सर्वेपि व्यवहाराः सिद्ध्यन्ति लोके। न च समुद्रादुदकात्मनः अनन्यत्वेपि तद्विकाराणां फेन तरङ्गादीनाम् इतरेतरभावापत्तिर्भवति न खलु भवति इति। न च परेषां न च तेषाम् इतरेतरभाव अनापत्तावपि समुद्रात्मनः अन्यत्वं भवति, समुद्रात्मनः अन्यत्वं भवति न भवति। एवञ्च समुद्रसकाशात् अनन्यत्वं च स्थितं, परस्परम् अन्यत्वं च स्थितं लोके। एवम् इहापि न च भोक्तृभोग्ययोः इतरेतरभावापत्तिः न च परस्मात् ब्रह्मणः अन्यत्वं भविष्यति इति। इहापि भोक्तृभोग्ययोः इतरेतरभावापत्तिर्वा इतरेतरभावापत्तिर्न भवति, परस्मात् ब्रह्मणः अनन्यत्वं भवति वा? तदपि भवति। परस्मात् ब्रह्मणः अनन्यत्वम् अङ्गीकृत्यैव एतेषां परस्परविभागः समर्थयितुं शक्यते। तद् यद्यपि भोक्ता तत्र भोक्ता नाम इदानीं ब्रह्म प्रपञ्चयोः यथा भेदेन व्यवहारः क्रियते, व्यावहारिकभेदम् आश्रित्य, तद्वदेव उभयोः विकारयोः अपि तावदेव खलु। आम्, सत्यं। तत्र किमस्ति? दृष्टान्तेपि समुद्रात् फेनः अन्यः इति व्यवहारः अस्ति, अनन्यः इत्यपि अस्ति, अनन्यः इत्यपि अस्ति। सः इदानीम् अपेक्षते, सः अंशः इदानीम् अपेक्षते। तथा फेन तरङ्गयोः अनन्यः इति व्यवहारो नास्ति। कदापि नास्ति, कदापि नास्ति, कदापि नास्ति। प्रपञ्चस्य समुद्रदृष्ट्या अस्ति, फेनत्वेन तरङ्गत्वेन च ऐक्यव्यवहारो नास्ति, कदापि नास्ति। आम्, ब्रह्मदृष्ट्या तु ऐक्यव्यवहारः अस्ति। तदस्ति, तदस्तु समुद्रदृष्ट्या अस्ति, अस्ति, ज्ञायते खलु। एवञ्च पश्यन्तु, अत्र प्रपञ्चस्य ब्रह्मणश्च भेदव्यवहारोऽपि अस्ति केनचित् रूपेण, परन्तु अभेदव्यवहारोऽपि अस्ति। इदं सर्वं यदयम् आत्मा, सर्वं खल्विदं ब्रह्म इत्यपि अभेदव्यवहारोऽपि अस्ति। जीवस्यापि भेदव्यवहारः अस्ति, अभेदव्यवहारोऽपि अस्ति ब्रह्मणा सह। परन्तु जीवस्य जडप्रपञ्चस्य च भेदव्यवहार एव, कदापि अभेदव्यवहारो नास्ति। इदं समर्थनीयम् इत्येव इदानीम् आगतं। तत् सम्यगेव समर्थयितुं शक्यते उक्तदृष्टान्तेन। लोके तथा दृश्यते चेत् तदादाय तर्को न, विपरीततर्को न कर्तव्यः इत्येव। अत्र अयं सूक्ष्मांशः अवगन्तव्यः। तदभिन्नाभिन्नस्य तदभिन्नत्वम् इति न्यायः अत्र न आनेतव्यः इति कुतः उक्तम् इत्युक्ते, वस्तुगत्या तदभिन्नाभिन्नस्य तदभिन्नत्वम् इति न्यायस्य व्यभिचारः अत्र नास्ति। यतोहि तदभिन्नाभिन्नस्य तदभिन्नत्वम् इति न्यायस्तु अत्यन्ताभेदस्थले एव वक्तव्यः इति निष्कर्षः। अत्र तु अत्यन्ताभेदो न, अत्र जीवब्रह्मणोः यः अभेदः सः अत्यन्ताभेदः, परन्तु ब्रह्मप्रपञ्चयोर्यः अभेदः सः अत्यन्ताभेदो न, किन्तु उपादानोपादेयभावकृतं तादात्म्यमित्येव भेदाभेदः सः।
एवञ्च तदभिन्नाभिन्नस्य तदभिन्नत्वम् इत्यत्र यद् अभिन्नत्वं एतादृशन्याययोजनाय यद् अभिन्नत्वं वक्तव्यं तद् अत्यन्ताभिन्नत्वम् अत्र तु अत्यन्ताभिन्नत्वं नास्ति तस्मात् भेदाभेदकृतं तादात्म्यमेव वर्तते प्रपञ्चः ब्रह्माभिन्नः इत्युक्ते किम् अत्यन्ताभिन्नः इति वक्तुं शक्यते वा अत्यन्ताभिन्नत्वम् अवश्यं न वक्तव्यं जडत्वचेतनत्वकृतवैलक्षण्यस्य सत्त्वात् तस्मात् भेदाभेदः भेदकल्पनाधीनः कल्पितभेद विशिष्टः अभेदः इत्येव वक्तव्यम् अतः उपादानोपादेयभावस्थले यथा तादात्म्यम् उच्यते तदेव अत्र वक्तव्यम् अतः सर्वथा अत्र तदभिन्नाभिन्नस्य तदभिन्नत्वन्यायः न सञ्चारणीयः लोकवत् इत्यत्र उक्तः यः दृष्टान्तः तत्रापि तथैव तत्रापि समुद्रस्य तत्रापि तदभिन्नाभिन्नत्वन्यायस्य सञ्चारः कुतो न जातः इत्युक्ते तत्रापि उपादानोपादेयभावः खलु वर्तते समुद्रस्तु उपादानं फेनवीचीतरङ्गबुद्बुदादीन् प्रति समुद्रस्य उदकरूपस्य समुद्रस्य उदकात्मना उपादानत्वं वर्तते इति कृत्वा उपादानोपादेयभावकृतं तादात्म्यमेव तत्र अस्ति न तु अत्यन्ताभेदः अत्यन्ताभेदस्थले एव तदभिन्नाभिन्नत्वन्यायः इत्यपि ज्ञातव्यम् यद्यपि भोक्ता न ब्रह्मणो विकारः भाष्यं पठ्यते यद्यपि भोक्ता न ब्रह्मणो विकारः तत् सृष्ट्वा तदेव अनुप्राविशत इति स्रष्टुरेव अविकृतस्य कार्यानुप्रवेशेन भोक्तृत्वश्रवणात् तथापि कार्यमनुप्रविष्टस्य अस्ति उपाधिनिमित्तो विभागः आकाशस्यैव घटाद्युपाधिनिमित्तः इत्यतः परमकारणात् ब्रह्मणः अनन्यत्वेपि उपपद्यते भोक्तृभोग्यलक्षणो विभागः समुद्रतरङ्गादिन्यायेन इत्युक्तम् इति अत्र जीवस्तु ब्रह्मणः विकारः इति न तदेव वैलक्षण्यं दर्शयति प्रपञ्चस्तु ब्रह्मणो विकारः जीवः इति केवलं चैतन्यांशमादाय विकारत्वं तस्य न वक्तुं शक्यते चैतन्यांशमात्रम् आदाय जीवस्य ब्रह्मणा सह अत्यन्तम् ऐक्यमेव वक्तव्यं न तु विकारत्वं तत् सृष्ट्वा तदेव अनुप्राविशति स्वरूप अविकृतस्यैव ब्रह्मणः कार्यानुप्रवेशेन भोक्तृत्वं व्यवह्रियते इति कृत्वा तथापि कार्यम् अनुप्रविष्टस्य अस्ति उपाधिनिमित्तो विभागः कार्ये अनुप्रविष्टः यः पदार्थः तस्य उपाधिकृतो विभागः वर्तते जीवस्य ब्रह्मणश्च वर्तते अवश्यं वक्तव्यम् औपाधिकभेदो वक्तव्यः औपाधिकभेदश्च वक्तव्यः एवञ्च औपाधिकभेदकृतः जीवब्रह्मणोर्भेदव्यवहारोऽप्यस्ति स्वरूपेण अत्यन्त ऐक्यकृतः अभेदव्यवहारोऽप्यस्ति तत्त्वमसि इति द्वयं योजनीयम् आकाशस्यैव घटाद्युपाधिनिमित्तः इत्यतः प्रपञ्चस्य तु तथा न एवं प्रपञ्चस्यापि तत्र परस्मात् कारणात् ब्रह्मणः अनन्यत्वेपि किं जातं प्रपञ्चस्य उपादानोपादेयकृतं तादात्म्यमात्रं न तु अत्यन्तैक्यम् इदं तु वैलक्षण्यमस्ति परस्मात् ब्रह्मणः अनन्यत्वेपि उपपद्यते भोक्तृभोग्यलक्षणो विभागः समुद्रतरङ्गादिन्यायेन इत्युक्तम् इदमेव अधिकरणेन निर्णीतम् इदानीं लोकवत् अयं विभागोऽपि उपपादयितुं शक्यते तस्मात् किं जातम् अद्वितीयात् ब्रह्मणः प्रपञ्चसृष्टिं यदि वदेम तर्हि प्रपञ्चे भोक्तृभोग्यभावो न स्यात् विभागो न स्यात् इति अयं तर्कः न कर्तुं शक्यते एतादृशतर्कस्य सर्वत्र अवकाशो नास्ति अग्रिमम् अधिकरणम् इदानीं न आरभ्यते केवलं तस्य उपक्रमं कृत्वा अहं विरमामि तदनन्यत्वम् आरम्भणशब्दादिभ्यः प्रसिद्धम् अधिकरणम् अभ्युपगम्य च इमं व्यावहारिकं भोक्तृभोग्यलक्षणं विभागं स्याल्लोकवदिति परिहारः अभिहितः न त्वयं विभागः परमार्थतोऽस्ति यस्मात् तयोः कार्यकारणयोः अनन्यत्वम् अवगम्यते इति अत्र अस्य अधिकरणस्य इदानीं आरम्भाय नूतना शङ्का नापेक्षते नूतनशङ्कां वारयितुम् इति न इदानीं भोक्त्रापत्त्यधिकरणस्य अधिकरणे घटकीभूता या शङ्का यश्च पूर्वपक्षः
तमेव पूर्वपक्षं वस्तुगतिमनुरुध्य समाधातुम् इदम् अधिकरणम् आरभ्यते इत्येव। इदानीं गतेषु अधिकरणेषु तदनन्यत्वं न तत्र न विलक्षणत्वादस्य तथात्वञ्च शब्दादित्यादि अधिकरणे अपि पूर्वस्मिन् भोक्त्रापत्यधिकरणे वा सर्वत्र कः विषयः इति पृष्टे समन्वयो विषयः इति वक्तव्यं। तत्रैव न अस्मिन् पादे सर्वत्र समन्वयस्य उपरि खलु तर्कः क्रियते, अतः समन्वयो विषयः। एवम् अधिकरणं यदा विरच्यते तदा एवं वक्तव्यं। समन्वयाध्याये किम् आसीत्? समन्वयाध्याये किञ्चित् विषयवाक्यम् इत्यासीत्। किञ्चित् विषयवाक्यं स्वीकृत्य तस्य विषयवाक्यस्य ब्रह्मपरत्वं वा अब्रह्मपरत्वं वा इति निर्णेतुम् अधिकरणानि कृतानि समन्वयाध्याये। तर्हि तत्र विषयवाक्यम् इदं वाक्यं विषयः इति आसीत्। इदानीम् अविरोधाध्याये तथा न। विशिष्य प्रथमे पादे कः विषयः इति पृष्टे किञ्चित् वाक्यं विषयः इति न, किन्तु समन्वयो विषयः इत्येव। समन्वयः विषयः। समन्वयस्य उपरि तर्काः क्रियन्ते। समन्वयः अयं जगत्कारणे ब्रह्मणि समन्वयः विरुध्यते, तर्केण विरुध्यते, तस्मात् अयं समन्वयो न कर्तव्यः इति पूर्वपक्षः। अयं समन्वयो न सम्भवति इति पूर्वपक्षः। सः सम्भवति इति सिद्धान्तश्च वक्तव्यः। तर्कः एतादृशस्तर्कस्तु लोके एव व्यभिचरितः, तस्मात् यः समन्वयः कृतः सः सम्भवत्येव इति सिद्धान्तः वक्तव्यः सर्वेषु अधिकरणेषु प्रायेण। तस्मात् समन्वयो विषयः इति वक्तव्यम्। समन्वयस्तु कथम् आक्षिप्यते? केनचित् तर्केण आक्षिप्यते। इदानीं भोक्त्रापत्यधिकरणे कश्चित् तर्कः कृतः, तेन तर्केण समन्वयः आक्षिप्तः, तस्य लोकवतो इति परिहारश्च निर्दिष्टः। इदानीं तदनन्यत्वम् आरम्भणशब्दादिभ्यः इति अधिकरणं किमर्थम् आरभ्यते? तत्र यद्यपि लोकवतो इति परिहारः निर्दिष्टः, तथापि विशिष्य विषयशोधनेन अत्र निष्कर्षः कर्तव्यः। परमार्थम् आलोच्य इत्युक्ते जगन्मिथ्यात्वम् आलोच्य, जगतो मिथ्यात्वम् अनुद्घाट्यैव एतावत्पर्यन्तं समाधानम् उक्तं। पश्यन्तु, तत् केवलम् अत्रैव इति न विलक्षणत्वाधिकरणेपि जगन्मिथ्यात्वविचारस्तु प्रसङ्गात् कृतः तावदेव। तत्र मायावी मायया किञ्चित् करोति इत्यादिकं प्रसङ्गात् उक्तं, परन्तु मिथ्यात्वसिद्धान्तो न व्युत्पादितः, सिद्धवत्कृत्य तत् किञ्चित् उक्तं तावदेव। तदा अनादाय अपि परिहारश्च कृतः। भोक्त्रापत्यधिकरणेपि तथैव जगन्मिथ्यात्वम् अनादाय एव परिहारः कृतः। यतोहि जगन्मिथ्यात्वं वक्तव्यमिति नास्ति इमं परिहारं पूर्वोक्तं परिहारं कर्तुं, यतोहि अनन्यत्वमस्तु। तथापि प्रपञ्चेन सह अनन्यत्वं नाम किं, ब्रह्मणः अद्वितीयत्वमस्तु, अनन्यत्वमिति न, ब्रह्मणः अद्वितीयत्वमस्तु। तथापि भवदुक्ततर्कस्तु मां प्रति न बाधको भवति, यतोहि उपादानोपादेय भावस्थलं उपादानोपादेय भावः खलु वर्तते प्रपञ्चस्य ब्रह्मणश्च मध्ये। उपादानोपादेय भावः यत्र वर्तते तत्र यः अभेदः सः अत्यन्ताभेदो न, तस्मात् तदभिन्नाभिन्नत्वन्यायः अत्र न प्रवर्तते तावदेव। एवञ्च जीवस्य ब्रह्म ऐक्यं भवतु, ब्रह्मणश्च प्रपञ्चोपादानत्वं भवतु, उभयत्रापि ऐक्यं, परन्तु ऐक्यम् एकरूपं न इत्युक्तं तावदेव। प्रपञ्चस्य ब्रह्मणश्च उपादेय भावो वर्तते, एतावदेव उक्तं। तत् मिथ्यापदार्थनिरूपितम् उपादानत्वं ब्रह्मणि इति तु एतावत्पर्यन्तम् अनुद्घाट्यैव समाधानम् उक्तं। तदुद्घाट्य यदा समाधानं दीयते तर्हि किं भवति? अनन्यत्वमेव अत्र वक्तव्यम्। इदम् अनन्यत्वं न तु अत्यन्तानन्यत्वं। भामतीकारेण उक्तं खलु, न खलु अयम् अनन्यत्वमित्यभेदं ब्रूमः। प्रपञ्चेन सह ब्रह्मणः अनन्यत्वं वयं कथयामः, परन्तु तत् अत्यन्त अनन्यत्वम्, अभेदो वा अत्यन्त ऐक्यं वा? न, अत्यन्त ऐक्यं न खलु वयम् अनन्यत्वं ब्रूमः, अनन्यत्वमित्यभेदं ब्रूमः, किन्तु भेदं व्यासेधामः। इत्युक्ते अत्यन्तभेदो नास्ति इत्येतद् वदामः, किन्तु भेदाभेद एव इति वदामः इति। तथा च मिथ्यात्वसिद्धान्तोपि इदानीम् आनेतव्यः अस्ति। मिथ्यापदार्थस्य प्रपञ्चस्य यदा ब्रह्मोपादानकत्वमुच्यते तदा अत्यन्त ऐक्यरूपं न भवति, तस्मात् अनन्यत्वमेव अत्र विवक्षितम्। एतादृशस्थले
अयं तर्कः न स्थितिं लभते इति वक्तुं विशिष्य समर्थनाय अग्रिमम् अधिकरणम् इत्येव। किञ्चित् आरम्भं कृत्वा त्यजामि। अभ्युपगम्य च इमं व्यावहारिकं भोक्तृभोग्यलक्षणं विभागं स्याल्लोकवत् इति परिहारः अभिहितः। अयं भोक्तृभोग्यलक्षणः विभागः कश्चन वर्तते, सः व्यावहारिकः, तं विभागम् अभ्युपगम्य अयं परिहारः अभिहितः। अयं विभागस्तु परमार्थतः अस्ति वा? परमार्थतः अयं विभागो नास्ति। अयं विभागः, अयं भेदः पारमार्थिकसत्यः इत्यपि न मन्तव्यं। यस्मात् तयोः कार्यकारणयोः अनन्यत्वम् अवगम्यते। कार्यकारणयोः अनन्यत्वम् अवगम्यते। कोऽर्थः? कार्यम् आकाशादिकं बहुप्रपञ्चं जगत् कारणं परं ब्रह्म, तस्मात् कारणात् परमार्थतः अनन्यत्वं व्यतिरेकेण अभावः कार्यस्य अवगम्यते। कुतः? आरम्भणशब्दादिभ्यः इत्यादिना भाष्यकारैः मिथ्यात्ववादः आनीयते। अस्तु, श्वः एव तस्य निरूपणं करिष्यामः। तद् आरब्धं चेत् तत्र विस्तरेणैव वक्तव्यम्। ॐ शन्नो मित्रः शं वरुणः शन्नो भूत्वजमा शन्नो इन्द्रो बृहस्पतिः